श्रीगुरुचरणकमलेभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ध्यानमूलं गुरुर्मूर्ति पूजामूलं गुरोर्पदम् मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। शिवो गुरुः शिवो देवः शिवो बन्धुशरीरिणाम् शिवो आत्मा शिवो जीवः शिवादन्यन्न किञ्चन। यस्येन्द्रियाणि सर्वाणि वर्तन्ते शिवकर्मसु स निस्तरिति संसार भुक्तिं मुक्तिं च विन्दते। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः।